अत्र दध्नाज इन्द्रियकामस्य जुहुयात् इत्यत्र दधिरूप गुणः द्रव्यम् इन्द्रियरूप फलावाप्त्यर्थं पुरुषार्थत्वेन विधीयते इति अभिहितम्। तदनन्तरम् अतश्च किं भवति, अत्र होमः आश्रयमात्रं न तु साधनत्वं होमस्य, केवलम् आश्रयत्वेनैव सम्बन्धः भवति इत्यपि तत्र उक्तं भवति। एवञ्च अन्यदपि पृष्टम्। अत्र सोमवता यागेन इष्टं भावयेत् इति उच्यते चेत् सोमवता इति मत्त्वलक्षणं, तदानीं सोमस्य अङ्गत्वं कथं ज्ञायते, तत्र प्रमाणं किम् इति पृच्छ्यते। प्रमाणं श्रुतिर्वा अथवा कल्पितश्रुतिर्वा अथवा वाक्यं वा। वाक्यमेव प्रमाणम् इति चेत् श्रुतिं कल्पयित्वा प्रमाणं भवति। तर्हि प्रत्यक्षश्रुतिरपि भवति, कल्पितश्रुतिरपि भवति, तयोः श्रुत्योः विरोधः भवति। कथं नाम, कल्पितश्रुत्यपेक्षया प्रत्यक्षश्रुतिः प्रबला भवति, प्रबलया प्रत्यक्षश्रुत्या साक्षात् अत्र सोमस्यैव अङ्गत्वं न यागस्यैव करणत्वं बोधितं भवति, अतः न भवति इत्युक्तम्। अन्यच्च सरि, किञ्च भवतु श्रुत्यन्तरकल्पनं, श्रुत्यन्तरं कल्प्यते इति उच्यते चेदपि तथापि तत्सह कृतः प्रत्यक्ष एव विधिः दात्वर्थ अङ्गत्वेन गुणं विधत्ते उत कल्पितं विध्यन्तरं सोमेन यजेत इति एकं वाक्यं विधिवाक्यं, तेन वाक्येन अत्र नैव अङ्गत्वं बोध्यते, परन्तु कल्पितश्रुत्या कल्पितविधिवाक्येनैव अङ्गत्वं बोध्यते इति उच्यते। तदानीं विरोधः भवति, यतः प्रत्यक्षश्रुतिः साक्षात् विनियोजकं, कल्पितश्रुतिस्तु विलम्बेनैव विनियोजकं भवति प्रत्यक्षश्रुति कल्पितश्रुतिप्रमाणम्। अतः तत्कथं भवति? अतः कल्पितश्रुति सहकृतं प्रत्यक्षश्रुतिप्रमाणं बोधकम् अङ्गत्वबोधकम् इति अस्माभिः साध्यते इति उच्यते चेत् तत्रापि दोषः उच्यते पूर्वपक्षिभिः। तथापि तत्सहकृतः प्रत्यक्ष एव विधिः दात्वर्थ अङ्गत्वेन गुणं विधत्ते उत कल्पितं विध्यन्तरं, कल्पितमिति चेत् न, कल्पितमेव विध्यन्तरम् अत्र प्रमाणं भवति इति चेत् न। श्रुतविधेः व्यर्थतापत्तेः मीमांसकैः अयं विषयः अङ्गीकृतः। वेदे एकस्यापि अक्षरस्य वैयर्थ्यम् अभूत् इति। पश्यन्तु, पूर्वोत्तरमीमांसा इति मीमांसाद्वयं, तत्र वयं विशिष्टाद्वैतिनः एकशास्त्रमिति वदामः, अद्वैतिनः द्वैतिनश्च भिन्नं शास्त्रमिति वदन्ति, यत्किमपि भवतु, परन्तु मीमांसाशास्त्रं वेदविचारात्मकं भवति, वेदवाक्यविचारात्मकं भवति। अत्र एकस्यापि वेद अक्षरस्य वैयर्थ्यं यथा न भवति तदा अस्माभिः सिद्धान्तः कृतः। अतः चोदनालक्षणोक्तो धर्मः इति तत्र उच्यते। अत्र शास्त्रयोनित्वादिति सूत्रम्, उत्तरमीमांसायां शास्त्रयोनित्वादिति, तत्र चोदनालक्षणोक्तो धर्मः चोदनाप्रमाणकः धर्मः इति। यदि एकस्य विधेः अथवा एकस्य पदस्य एकस्य अक्षरस्य वैयर्थ्यं वदेत् तर्हि किं भवेत्? समानन्यायेन सर्वस्यापि वेदस्य अप्रामाण्यमस्तु इति स्यात्, आशङ्का भवेत्। अतः एकस्यापि अक्षरस्य वेदाक्षरस्य अप्रामाण्यं न भवेत्, वैयर्थ्यं न भवेत् इति प्रतिज्ञा भवति मीमांसकानाम्। अत्र कल्पितश्रुत्या सोमनिष्ठं करणत्वं बोध्यते इति उच्यते चेत् तदानीं वदन्ति श्रुतविधेः व्यर्थतापत्तेः, सोमेन यजेत इति प्रत्यक्षश्रुतिः अस्ति, तस्याः श्रुतेः वैयर्थ्यं व्यर्थतापत्तेः इति। तर्हि न हि तेन तदा गुणः विधीयते, नैव गुणः विधीयते। कुत इति चेत् कल्पितविधि विध्यन्तर अङ्गीकारात्,
कल्पन्तर विद्यन्तरं कल्पितं भवति तद् अङ्गीकृतं खलु तर्हि एतत् किमर्थम् अतः कल्पितेन विद्यन्तरेणैव प्रामाण्यम् अङ्गत्वे प्रामाण्यं वक्तव्यं नो चेत् श्रुतविधिरपि व्यर्था भवति एवं कल्पितविधिरपि व्यर्थः भवति अतः दोषः अस्तु नापि धात्वर्थः नैव धात्वर्थः बोध्यते धात्वर्थो नाम यागः यागः बोध्यते इति उच्यते चेत् सोऽपि दोषः तस्य वचनान्तरेण विहितत्वात् ज्योतिष्ठोमेण सर्वकामो विजेत इति वाक्येन यागः विहितः पुनः अत्र विद्यन्तरेण धात्वर्थः यागः विधीयते इति उच्यते चेत् तत्रापि वैयर्थ्यं भवति अतः प्रत्यक्षश्रुतिवचनेन गुणोऽपि न विधीयते यागोऽपि न विधीयते यतः अत्र सिद्धान्तरीत्या विपरीततया एव खलु तैः कल्पितः अतः तस्य वचनान्तरेण विहितत्वात् इत्युच्यते अथ श्रूयमाण एव विधिः कल्पितश्रुतिसहकृतः सहकृतः नाम श्रुतिः कल्पिता कल्पिता श्रुतिः प्रत्यक्षश्रुतिम् उपकरोति तेन उपकारेण अत्र अङ्गत्वे प्रमाणं भवति इति उच्यते चेत् श्रुति सहकृतः धात्वर्थ अङ्गत्वेन गुणं विधत्ते इति चेत् तर्हि तत्र कथं धात्वर्थस्य अन्वयः सामान्यतः पश्यन्तु सोमेन यजेत इति उच्यते तर्हि सोमेन यागं भावयेत् इत्यर्थः अधुना अन्या श्रुतिः कल्पिता भवति सोमस्य करणत्वं बोध्यते सोमस्य करणत्वं यदा भवति तदा कथं भवेत् सोमेन इति करणत्वं सोमस्य प्रत्यक्षश्रुत्या सोमेन यागं भावयेत् इति भवति तयोः कथम् अन्वयः सोमेन यागं भावयेत् यागेन इष्टं भावयेत् इति वाक्यद्वयं वा अथवा सोमेन यागेन इष्टं भावयेत् इति समानाधिकरण्येन वा पूर्वमेव खण्डितं महेश्वरन् महाभागैः खण्डितमेव सामानाधिकरण्यं नैव सिद्ध्यति यतः सोमः द्रव्यं भवति यागस्तु क्रिया भवति क्रिया द्रव्ययोः सामानाधिकरण्यं नैव सिद्ध्यति अत्र गौः शुक्लागौः रक्तागौः श्वेतागौः इत्युच्यते तदानीं सामानाधिकरण्यं सिद्ध्यति गुणद्रव्ययोः परन्तु खण्डः मुण्डः पूर्णशृङ्गो गौः इति उच्यते खण्डः नाम शृङ्गस्य छेदनं खण्डः मुण्डः शृङ्गस्य दर्शनमेव नास्ति एवं पूर्णशृङ्गः इत्युच्यते एतत् त्रयमपि एकत्र नैव मिलति खलु यतः परस्परं विरुद्धत्वात् नाम गुणेष्वेव अथवा द्रव्येष्वेव परस्परविरुद्धानां विशेषणानाम् अन्वयः न भवति अत्र तु सोमरूपद्रव्यस्य यागरूपक्रियायाश्च कथं समानाधिकरण्यं भवति सामानाधिकरण्यमेव न सिद्ध्यति अतः तदुच्यते अत्र कथं धात्वर्थस्य अन्वयः करणत्वेन इति चेत् धात्वर्थः यागः करणत्वेन अन्वयति इति वक्तव्यम् एवम् उच्यते चेत् तद् न कुतः अन्वय अनुपपत्तेः अन्वय एव न सम्भवति कुतः न हि सम्भवति दद्ना होमेन इति च अन्वयः दद्ना इन्द्रियकामश्च जुहुयादित्यस्ति तत्र दद्ना होमेन इति नैव भवति दद्ना होमं भावयेत् होमेन फलं भावयेत् इत्येव सिद्ध्यति न तु दद्ना होमेन इति द्रव्यक्रिययोः सामानाधिकरण्यं नैव सिद्ध्यति अथवा साध्यत्वेन एव अन्वयः दद्ना होमं भावयेत् इति चेत् दद्ना होमं भावयेत् इति अन्वयः भवतु इति तदपि न तदा सति अत्र किम् उदाहृतं विधाने वा अनुवादे वा यागः करणमिष्यते इत्येव उक्तं विधिस्थले वा अनुवादस्थले वा धात्वर्थः यागः करणत्वेनैव अन्वयति यदि वार्तिकम् उदाहृतं पूर्वपक्षिभिः नाम सिद्धान्तिच्छायया तत्र आक्षिप्तम् एवञ्च अनुवादस्थलेपि
धात्वर्थस्य यागस्य वा होमस्य वा करणत्वेन खलु अन्वयः वक्तव्यः। अत्र तु किं जातमिति चेत् दद्ना होमं भावयेति साध्यत्वेन भवति। तर्हि साध्यत्वेन अन्वयः यदा भवति तदानीम् अनुवादेपि धात्वर्थः करणत्वेनैव अन्वेति। नाम सर्वेष्वपि स्थलेषु धात्वर्थः यागः वा अथवा होमो वा कर्म करणत्वेनैव अन्वेति इत्येव खलु भवति। यदि भवद्भिः प्रतिज्ञा कृता इयं प्रतिज्ञा बाध्यते अतः नैव अङ्गीक्रियते एवम् अन्वेति इत्येतत् उपेक्षितं स्यात्। उपेक्षितम् उदासीनतया त्यक्तं स्यात्। त्यक्तं चेत् तव वचनं तवैव अप्रमाणं भवति। अतः एवं नैव सिद्ध्यति। एवं विवक्षितवाक्यार्थस्य विना एव मत्वर्थलक्षणया अङ्गीकृतः स्यात्। तर्हि किं जातं मत्वर्थलक्षणां विना वाक्यार्थः उक्तो भवति। दद्ना होमं भावयेत्। दद्ना वयमपि एवमेव खलु वदामः सोमेन यागं भावयेत् दद्ना होमं भावयेत् इत्येव वयमपि वदामः। पूर्वपक्षी वदति मत्वर्थलक्षणा नाङ्गीक्रियते अस्माभिः। मत्वर्थलक्षणा नास्ति खलु। नास्ति चेत् तथैव सर्वं सिद्धं भवति। अत्र महता प्रयासेन भवद्भिः सोमवता यागेन इष्टं भावयेत् इति मत्वर्थलक्षणा अत्र आश्रिता। किमर्थम् एवम् आश्रयणम्? अतः दोष एव। अतः तस्मात् न गुणविधौ मत्वर्थलक्षणा गुणविधौ मत्वर्थलक्षणा नैव सम्भवति इति पूर्वपक्षी वदति। तर्हि अत्र पृच्छति वार्तिककाराः परमप्रामाणिकाः। नाम अस्मत् सम्प्रदाये सर्वेष्वपि वेदान्तेषु वा इतरशास्त्रेषु वार्तिककाराः वदन्ति इति उच्यते चेत् कुमारभट्ट एव। सर्वेषामपि दर्शनानां वार्तिककाराः भवन्ति। तथापि सामान्यतया दर्शनेषु वार्तिककाराः इति व्यवह्रियते चेत् कुमारभट्टपादाः एव। न्यायवार्तिकमस्ति व्याकरणवार्तिकमस्ति सर्वत्रापि अस्ति। महाभाष्यकाराः इति चेत् पतञ्जलिमहर्षि एव। तत्र नामनिर्देशे एव मास्तु। एवं सम्प्रदाये एवमस्ति। दर्शनसम्प्रदाये एवं भवति। भट्टाचार्यः वदति इति उच्यते चेत् गदाधरभट्टाचार्यः। एवं भट्टपादाः वार्तिककाराः इति चेत् कुमारभट्टपादाः। एवमेव आचार्याः इति वदन्ति। आचार्याः नाम उदयनाचार्याः। न्यायशास्त्रे कुसुमाञ्जलिं रचितवन्तः। तेषाम् आचार्यपदेन व्यवहारः एवं भवति। एतादृशाः वार्तिककाराः भवन्ति कुमारभट्टपादाः। तेषां प्रामाणिकत्वं सर्वप्रसिद्धं। तर्हि तैः एवम् उच्यते विधाने वानुवादेव यागः करणमिष्यते इति उक्तं। तैरेव खलु सर्वेष्वपि स्थलेषु करणत्वमेव धात्वर्थस्य यागस्य होमस्य दानस्य वा करणत्वमेव विधिस्थले वा अनुवादस्थले वा इति स्वयं तैः उक्तं। तद् प्रमाणं वा अप्रमाणं वा इति पूर्वपक्षिणं प्रति पृच्छति सिद्धान्तच्छायया। इति चेत् सत्यं कुमारभट्टपादैः एवम् उक्तमेव। परन्तु तत्र कारणमस्ति। अत्र हेतुद्वयम् उच्यते। प्रथमो हेतुः यत्तु विधाने वा अनुवादे वा इति वार्तिकं तत् प्रतीतिम् अवलम्ब्य न वस्तुगतिम्। प्रथमं रजतं पश्यति कश्चन इदं रजतमिति ज्ञानमागच्छति। अन्यः कश्चन नेदं रजतं शुक्तिरेषा इति वदति। अत्र इदं रजतमिति मया ज्ञायते। मम मित्रेण तु इदं रजतं न शुक्तिरेषा इति। तत्र मम प्रतीतिः एवं भवति इदं रजतमिति। अन्यस्य प्रतीतिस्तु एषा शुक्तिः इति। तत्र कारणं किं? मम दोषः तस्य प्रामाणिकत्वं। तस्य तु चक्षुषी दोषो न भवति। मम तु चक्षुषी दोषः अस्ति। अतः करणदोषेणैव इदं रजतम् इति मया गृहीतम्। अन्येन तु शुक्तिरेषा इति गृहीता। अनन्तरं सः वदति नेदं रजतं शुक्तिरेषा इति बोधयति। अतः बाधकज्ञानम् आगच्छति। एतत् ख्यातिवादे भवति। अस्तु,
एवमेव प्रतीतिबलादेव सर्वमपि वाक्यजातम् आलोच्य वक्तव्यम् पूर्वापरपर्यालोचनां विना अर्थः वर्ण्यते चेत् विपरीतबुद्धिरेव भवति इति भगवता उपदिश्यते मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् इत्यस्ति मामुपेत्य माम् इति द्वितीयान्तपदम् पुनर्जन्म दुःखालयम् अशाश्वतम् कुत्र अन्वेति माम् इति द्वितीयान्तं भवति द्वितीयान्तं पदं तत् दुःखालयं द्वितीयान्तं पदम् अशाश्वतं द्वितीयान्तं पदं सर्वं भगवति अन्वेति वा नैव भवति सामान्यतः श्रूयमाणे मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम् इति सर्वं द्वितीयान्तपदं सामानाधिकरण्येनैव भवति अतः भगवत्यपि तद् भ्रान्त्या गृह्येते परन्तु पूर्वापरपर्यालोचना आवश्यकी तत्र पूर्वस्मिन् वाक्ये किं भवति अनन्तरवाक्ये किं भवति इत्येवं सर्वं दृष्ट्वा आलोच्यते चेत् भगवन्तं पुरुषोत्तमं सम्प्राप्य दुःखालयं संसारं नैव प्राप्नोति इत्येव अर्थः अस्माभिः वर्ण्यते अतः सर्वत्र एवमेव भवति अत्र किमुच्यते आचार्यैः अत्र एकः अस्ति अग्निहोत्रं जुहुयात् इति वाक्यं न जानाति अग्निहोत्रं जुहोति अग्निहोत्रं जुहुयात् इति वाक्यं न जानाति तदर्थः अपि तेन न ज्ञायते वाक्यमेव न ज्ञायते चेत् कथम् अर्थः ज्ञायते नैव तेन ज्ञायते एवं दद्ना जुहोति इति एकं वाक्यमेव सः जानाति अयम् एकः विषयः अन्यो विषयः प्रतिपदाधिकरणम् अनन्तरं षष्ठाद्य अधिकरणम् अनन्तरं भावार्थाधिकरणम् इति अधिकरणत्रयमस्ति क्या उक्तं षष्ठाद्य अधिकरणम् उक्तं षष्ठाद्याधिकरणे सुखकामो विजयते इत्यस्ति किं साध्यत्वेन अन्वेति स्वर्गकामः इति स्वर्गकामपदस्य स्वर्गे लक्षणं स्वर्गः इत्यर्थः अतः स्वर्गं यागेन भावयेत् इति वाक्यार्थो भवति परन्तु अत्र साध्यं किम् इति चेत् स्वर्गं यागेन भावयेत् इति न यागं भावयेत् इत्येव भवति अत्र ह्यः गणपतिभट्टैः उक्तम् आचार्यैः उक्तं कश्चन लिखितवान् यागेन स्वर्गकामं भावयेत् स्वर्गं भावयेत् इति न उक्तं यागेन स्वर्गकामं भावयेत् इति अन्वयः केनचित् लिखितः इति एवं रीत्या अत्र स्वर्गकामपदेन स्वर्गः उच्यते परन्तु यागं भावयेत् समानपदोपात्तम् इत्युच्यते समानपदोपात्तं नाम किम् इति चेत् एकस्मिन्नेव पदे अत्र यजेत इति धात्वर्थः यजि धातुना उच्यते प्रत्ययेन भावना उच्यते भावनायां धात्वर्थस्य कारणत्वेन अन्वयः इति अस्माभिः उच्यते पूर्वपक्षे किं वदति भावनायां साध्यं किम् अत्र अंशत्रयम् अपेक्षते खलु किं भावयेत् केन भावयेत् कथं भावयेत् किं भावयेत् इत्येव प्रथमं भवति पंचदशाः प्रथमं जानाति अनन्तरम् इच्छति अनन्तरं प्रयतते तदनन्तरं करोति अन्ते च भुङ्क्ते प्रथमं जानाति ज्ञानम् आवश्यकं किं ज्ञानं स्वर्गविषयकज्ञानं तत्साधनविषयकज्ञानं जानाति अनन्तरम् इच्छति इच्छा आवश्यकी यत् इच्छया विना प्रवृत्तिः नैव भवति अतः इच्छा आवश्यकी जानाति इच्छति तदनन्तरं मानसिकव्यापारः प्रयत्नः यतते तदनु करोति कायिकव्यापारः अन्ते च भुङ्क्ते फलम् अनुभवति इत्युच्यते एवञ्च प्रथमं ज्ञानम् अनन्तरम् इच्छा एवमेव खलु गच्छति अत्र किं भावयेत् इति प्रश्नः आगच्छति भावना ज्ञाता प्रवृत्तिः यजेत इति प्रत्ययेन तर्हि तत्र किं भावयेत् इति चेत् यागं भावयेत् इत्युक्तं नैव यागः पुरुषार्थो न भवति क्लिष्टकरः कस्यापि एकः श्लोकः उच्यते पुण्यस्य फलमिच्छन्ति पुण्यं नेच्छन्ति मानवाः
न पापफलमिच्छन्ति पापमिच्छन्ति मानवाः इत्युच्यते। अतः पुण्यस्य पुण्यप्रवृत्तिः नैव भवति, पुण्यफलं मात्रम् अस्माकम् आवश्यकम् इत्येव। अतः यागादिकं तु क्लिष्टकरं भवति। कर्म इति चेत् कायिकं, वेदान्ते उपासनम् इत्युच्यते। उपासनं नाम भगवच्चिन्तनं, भगवतः प्रवृत्तिः, स्वरूपचिन्तनं, दिव्यमङ्गलविग्रहचिन्तनम् एवं रीत्या वयं वदामः। तद् ध्यानमपि अस्माकं क्लेशाय भवति। तदपेक्षया विषयान्तरं चिन्तयामश्चेत् तदानीं सन्तोषाय भवति इति। तर्हि कायिकं यागादिकरणं तु क्लेशाय भवति इति कृत्वा यागः करणत्वेनैव भवति, न साध्यत्वेन। दात्वर्थः करणत्वेनैव अन्वेति इति षष्ठाध्याधिकरणे सिद्धान्तः कृतः। सः विषयः अनेन ज्ञातः, नाम विधानेवानुवादेव इत्यत्र अयं विषयः ज्ञातः। तदुच्यते यावत् हि अग्निहोत्रं जुहुयात् इति वाक्यं न आलोच्यते तद्वाक्यं न जानाति। केवलं दद्नाजुहोति इति वाक्यम् आलोच्यते। दद्नाजुहोति इति एकं वाक्यं तेन आलोच्यते, नाम अधिकारिणा। एवं तदा षष्ठाद्यन्यायेन होमस्य अभाव्यतां जानताम्। अभाव्यत्वं साध्यत्वं न भवति। भाव्यं नाम साध्यम् इत्यर्थः, अभाव्यं नाम न साध्यम्। अतः साधनत्वेनैव अन्वयः इति जानताम्। एवं प्रतिपदाधिकरणम् इति एकम् अधिकरणम्। अत्र पश्यन्तु, स्वमेन यजेत, हिरण्यम् आत्रेयाय ददाति, स्वर्गकामो यजेत, एवं रीत्या बहूनि वाक्यानि सन्ति। प्रतिपदाधिकरणे तत्र विचार्यते, नाम द्वितीयाध्याये प्रथमम् अधिकरणं। तत्र वर्णकद्वयं भवति पूर्वमीमांसायां। वर्णकद्वयं नाम एकमेव अधिकरणं वर्णकद्वयनिष्ठत्वेन विचारितं भवति। तत्र बहूनि वाक्यानि, बहूनि पदानि सन्ति। बहूनि वाक्यानि एकैकस्मिन् वाक्ये, पदसमूहे एव खलु वाक्यम्। अतः पदसमूहात्मके वाक्ये बहूनि पदानि सन्ति। तेभ्यः पदेभ्यः सर्वेभ्यः अपूर्वं जायते उत एकस्मात् पदात् इति चिन्त्यते। अपूर्वाधिकरणं तत् अपूर्वं साध्यते। तत्र अपूर्वं विना फलं न सिद्ध्यति। प्रातः अपि उक्तम्। मीमांसकैः भगवत्प्रीतिः नैव अङ्गीक्रियते। अतः कर्म नाम क्षणचतुष्टयमेव तिष्ठति। अधुना यागः अनुष्ठितश्चेत् क्षणचतुष्टये नश्यति। एवञ्च नष्टस्य कर्मणः कालान्तरभाविनः फलस्य कृते कथं कारणत्वम्? अतः न भवति इति कृत्वा अपूर्वम् अत्र कल्प्यते। अर्थापत्तिप्रमाणेन अपूर्वं कल्प्यते। तद् अपूर्वञ्च यजमाननिष्ठं। यः यागम् अनुतिष्ठति तस्मिन् अस्ति इति अपूर्वं फलप्राप्तिपर्यन्तं भवति इति अङ्गीकृतम्। अतः एवम् अङ्गीकृतं तैः तदुच्यते अत्र अपूर्वं तावत् सर्वेभ्यः पदेभ्यः प्राप्यते उत एकेन पदेन इति चिन्ता। पूर्वपक्षी वदति वेदः वेदे विधिवाक्यमेव उपदिशति। विधिवाक्ये यावन्ति पदानि सन्ति तावन्ति सर्वाण्यपि पदानि अपूर्वं बोधयन्ति। मिणिगमकविरहात् मिणिगमकं नास्ति। मिणिगमकं नास्ति इति कृत्वा सर्वम् एवमेव भवति। सर्वेभ्यः पदेभ्यः अपूर्वं बोध्यते एव इति पूर्वपक्षिणा उच्यते। सिद्धान्ती नैव अङ्गीकरोति। सामान्यतः अपूर्वमित्येव कल्पितं भवति। तत्र एकं कल्पितं तद् शृङ्खलया बहूनि अपूर्वाणि कल्पनीयानि। एकैकस्मात् पदात् अपूर्वम् इति उच्यते चेत् प्रतिपदम् अपूर्वं कल्पनीयम्। अतः अनेककल्पनम् अन्याय्यम्। एकेनैव कल्पनेन संसिद्ध्यति चेत् बहुकल्पनं तु नैव अङ्गीक्रियते। अतः कल्पनं तावत् नैव। वयम् एकमपि अपूर्वं मास्तु इति वदामः। इतरे शास्त्रकाराः उदयनाचार्याः
पदमाञ्जलो वदन्ति मीमांसकोऽयं तोषयितव्यः भीषयितव्यश्च इति। किमर्थं तोषयितव्यः इति चेत् वेदप्रामाण्यं साधयति, अतः मीमांसकोऽयं तोषयितव्यः। परन्तु ईश्वरं नाङ्गीकरोति, ईश्वरं नाङ्गीकरोति इति भीषयितव्यः इति उदयनाचार्याः वदन्ति। अतः वयम् अपूर्वं नैव अङ्गीकुर्मः, परन्तु मीमांसकाः अङ्गीकुर्वन्ति, तदपि एकस्मादेव पदात् इत्युक्तम्। अनन्तरं एतत् प्रतिपदाधिकरणे सिद्धान्तः। बहूनि पदानि यद्यपि सन्ति, एकस्मादेव पदात् अपूर्वम् इति तैः कल्पितम्। तदनन्तरं भावार्थाधिकरणं भवति। तस्मिन् अधिकरणे तत्र भावशब्दाः इति भाव इति पदं तावत् सूत्रे अस्ति, द्वितीयाध्याये प्रथमाधिकरणे, अतः भावार्थाधिकरणम् इति तस्य नाम आगतं। तस्मिन् अधिकरणे भावशब्दः श्रुतः, भावार्थाः एव, नाम भावार्थाः नाम भावनावाचिशब्दाः इत्यर्थः। भावनावाचिशब्दाः नाम विधिपदानि, क्रियापदानि, तत्रापि लिङ्गडितपदानि। ददाति इत्येतत् वर्तमान लट् प्रयोगः अस्ति चेत् तद् न अङ्गीक्रियते, परन्तु एतदेव विधिपदान्येव अङ्गीकृतानि, तेभ्यः एव भवति। पूर्वपक्षी वदति भव्यं भूतं भव्याय उपदिश्यते इति। सिद्धं वस्तु साध्याय स्वर्गाय कृते उपदिश्यते यदि पूर्वपक्षी वदति, वयं तु एतत् अङ्गीकुर्मः। किमर्थमिति चेत् अत्र स्वयं सिद्धं वस्तु अस्ति चेदपि तद्वस्तु पुरुषव्यापारव्याप्यं भवति। पुरुषव्यापारव्याप्यं नास्ति चेत् तेन वस्तुना किमपि प्रयोजनं नास्ति। अतः सिद्धवस्तुना नैव अपूर्वं लभ्यते सिद्धवस्तुवाचिना शब्देन, परन्तु क्रियापदेनैव। लिङ्गन्तं पदमस्ति, लिङ्पदं यदस्ति तदैव भावनावाचि, तेन पदेनैव अपूर्वं लभ्यते इत्युक्तम्। तेन अधुना किं ज्ञातं? प्रथमं अग्निहोत्रं जुहुयात् स्वर्गकामः वा अग्निहोत्रं जुहोति इति वाक्यं वा न जानाति, नैव आलोचितम् एतत् वाक्यं। दद्रा जुहोति इति एकं वाक्यमेव आलोचितं। तदनन्तरं षष्ठाद्यन्यायेन दात्वर्थस्य साध्यत्वं न भवति, साधनत्वमेव भवति इत्यपि ज्ञातं। तदनन्तरं प्रतिपदाधिकरणे एकमेव पदम् अपूर्वजनकम् अपूर्ववाचकम् इत्यपि ज्ञातं। भावार्थाधिकरणेन क्रियापदमेव अपूर्वजनकम् अपूर्ववाचकम् इत्यपि ज्ञातम्। एतादृश एव प्रतिपदाधिकरण भावार्थाधिकरण वासनावासित अन्तःकरणानाम्, अन्तःकरणं मनः, मनसि एतदेव स्थापितं भवति। दात्वर्थः करणत्वेनैव अन्वेति, साध्यत्वेन नान्वेति। एतदेव अपूर्ववाचकम्, अपूर्वञ्च क्रिया जन्यं भवति इत्येवं रीत्या तेन ज्ञायते। अतः वासनावासित अन्तःकरणानाम् अधुना त्रीणि अधिकरणानि उक्तानि। एकं वाक्यं दद्रा जुहोति इति वाक्यं, तज्ज्ञानं। त्रयाणाम् अधिकरणानां सिद्धान्तः स च तेन ज्ञातः। तादृश वासनावासित अन्तःकरणानां तद्वासना संस्कारः अस्ति, तेन संस्कारेण अनेन ज्ञातम् भवति एव। तादृशी मतिः, एतादृशी मतिः विधाने वा अनुवादे वा यागः करणमिष्यते इति मतिः भवति। तर्हि तदानीं मत्वर्थलक्षणं दधिमता होमेन इष्टं भावयेत् इति। दद्रा जुहोति इति वाक्येपि मत्वर्थलक्षणा आश्रिता, अतः दधिमता होमेन इष्टं भावयेत् इति ज्ञायते तेन। अतः तादृशस्यैव एतादृशी मतिः भवति इत्युच्यते। अत्र पश्यन्तु, प्रतिपदाधिकरणे किमुच्यते, एवं भावार्थाधिकरणे किमुच्यते इति अत्र आचार्यैरेव बोध्यते। प्रतिपदाधिकरणे हि सोमेन यजेत इत्यादिषु किं गुण दात्वर्थयोः फलभावनाकरणत्वेन अन्वयः उत एकस्य एव इति सन्दिह्य। अत्र प्रतिपदाधिकरणे हि प्रथमवर्णके भवति, द्वितीयाध्याये प्रथमाधिकरणे प्रथमपादे
प्रथमवर्णके एवं सोमेन चेत् इत्यादिषु किं गुणदात्वर्थयोः गुणवाचिपदस्य दात्वर्थस्य च फलभावनाकरणत्वेन अन्वयः भवति उत एकस्यैव पदस्य इति सन्दिह्य प्रधानसम्बन्धलाभात् प्रधानसम्बन्धः यागस्यापि भवति एवं द्रव्यस्यापि भवति प्रधानसम्बन्धः फलभावनासम्बन्धः हविषा विना द्रव्येन विना फलं न भवति एवं यागेन विना फलं न सिद्ध्यति अतः द्वयोरपि सम्बन्धः अस्त्येव अतः प्रधानसम्बन्धः द्वयोरपि समानं भवति अतः विनिगमनः विरहात् विनिगमकं नास्ति एतदेव स्वीकार्यम् एतद् न स्वीकार्यम् इति विनिगमकं नास्ति विरहात् च सर्वेषां फलभावनाकरणत्वेन अन्वयम् आक्षिप्यते सर्वेषामपि द्रव्याणां क्रियाणां च अत्र फलभावनाकरणत्वम् अस्तु इति आक्षिप्य लाघवात् एकस्य एव फलभावनाकरणत्वम् इत्युक्तम् एकस्यैव अत एव प्राभाकरमीमांसकाः किं वदन्ति अत्र वेदे लोके कार्ये बुद्धिः जायते कार्ये एव बुद्धिः शक्तिः भवति इति प्राभाकरमीमांसकाः वदन्ति लोके वेदे कथं भवति इति चेत् अपूर्वकार्ये इति वदन्ति नाम विधिवाक्यानि प्रमाणानि तत्र विद्यमानानि सर्वाण्यपि पदानि अपूर्वकार्यवाचीनि यदि प्राभाकरैः अङ्गीक्रियते सर्वम् अपूर्ववाची इति अतः तैः एवम् अङ्गीकृतम् अतः अत्र फलभावनाकरणत्वेन अन्वयम् आशङ्क्य लाघवात् एकस्य एव फलभावनाकरणत्वम् इत्युक्तम् तदनन्तरं तत् किं भावनाकरणत्वं हि भावनाभाव्यनिर्वर्तकतया भावनायां करणत्वेन अन्वयः इति चेत् कोऽर्थः भावना प्रवृत्तिभाव्यं साध्यं तद् निर्वर्तकतया नाम स्वर्गप्राप्तिः आवश्यकी स्वर्गः आवश्यकश्चेत् स्वर्गः साध्यो भवति तस्य साध्यत्वं चेत् कथं साध्यते इति चेत् यागेन अतः यागे प्रवृत्तिः तद्व्यापारेण अपूर्वं जायते तेन अपूर्वेण स्वर्गाप्तिः इति निर्वर्तकतया तदुच्यते भाव्यं च स्वर्गादि न अदृष्टमन्तरेण नैव साधयति स्वर्गं दात्वर्थः न अदृष्टम् अन्तरेण इति अनेकेषां करणत्वम् अनेकेषां पदानां करणत्वं नाम क्रियाणां द्रव्याणां सर्वेषामपि करणत्वं भावनाकरणत्वम् अङ्गीकृतं चेत् एकैकस्यापि अदृष्टं कल्पनीयम् एकैकस्य अदृष्टं कल्प्यते चेत् अनेक अदृष्टकल्पना प्रसङ्गः अदृष्टानि बहूनि कल्पनीयानि भवन्ति प्रसङ्गः नाम किम् अनिष्टस्य प्राप्तिः प्रसङ्गः अतः अनिष्टमेव तद्भवति बहुकल्पनं नैव अपेक्षते अतः अदृष्टकल्पना प्रसङ्गात् तस्मात् एकस्यैव करणत्वम् एकस्यैव दात्वर्थस्य वा अथवा द्रव्यस्य वा एकस्यैव करणत्वम् अङ्गीकृतम् एतत् प्रतिपदाधिकरणे साधितं भवति तदनन्तरं यदापि एकस्य फलभावनाकरणत्वम् अस्तु तद् कस्य द्रव्यस्य वा दात्वर्थस्य वा इति चेत् तदपि किं द्रव्यगुणयोः फलभावनाकरणत्वम् उत दात्वर्थस्य इति भावार्थाधिकरणे सन्दिह्य सन्देहः आगतः तत्र द्रव्यगुणयोः एव भावनाकरणत्वं भूतं भव्याय उपदिश्यते भूतं सिद्धं वस्तु भव्याय साध्याय स्वर्गाय उपदिश्यते इति अत्र विधीयते इत्यर्थः इति न्यायात् इति आशङ्क्य दात्वर्थस्य एव भावनाकरणत्वं दात्वर्थस्यैव सम्भवति न तु द्रव्यस्य कुतः इति चेत् पदश्रुतेः बलीयस्त्वात् इत्युक्तं पदश्रुतिः पूर्वम् उक्तं खलु यजेत इति समानपदश्रुतिः एकस्मिन्नेव पदे भावनापि श्रुता एवं दात्वर्थोऽपि श्रुतः झटिति तस्य अन्वयः दात्वर्थस्य करणत्वे
अन्वयः भवति। तर्हि षष्ठाध्याधिकरणे तु समानपदोपात्तत्वात् यागस्य साध्यत्वमस्तु इति चेत् नैव प्रष्टव्यम्। अपुरुषार्थत्वात् त्यक्तं तत्। यागः पुरुषार्थो न भवति, पुरुषार्थसाधनं भवति, अतः तत्र त्यक्तः, साध्यत्वं नास्ति इति। अत्र तु एवं न। किमर्थम् इति चेत् करणत्वमेव अङ्गीकृतं, करणत्वं चेत् झटिति बुद्धौ स्थितं भवति इति कृत्वा एवं भवति। अतः आशङ्क्य धात्वर्थस्य एव भावनाकरणत्वं पदश्रुतेः बलीयस्त्वात्, पदश्रुतिरेव बलीयसी, अतः अत्र यागस्यैव धात्वर्थस्यैव करणत्वम् इत्युक्तम्। अतश्च सिद्धम् एतत् वाक्यान्तर अनालोचन दशायाम्। अग्निहोत्रं जुहोति इति वाक्यं न आलोचितम्, केवलं षष्ठाध्याधिकरणन्यायः, एवं प्रतिपदाधिकरणन्यायः, भावार्थाधिकरणन्यायः, एतद् न्यायत्रयम् आलोचितं। तेन विधानेव अनुवादेव इति अत्र निर्णयः कृतः। तदुच्यते एतत् वाक्यान्तर अनालोचनदशायां गुणविधावपि धात्वर्थस्य करणत्व आशङ्कायां गुणपदे मत्वर्थलक्षणा। गुणपदेपि दधिरूपे गुणपदेपि दधिवाचिनि गुणवाचिनि दधिपदेपि अत्र मत्वर्थलक्षणा भवति इति तत्र उक्तम्। वस्तुतः सर्वमपि ज्ञातम्, अग्निहोत्रं जुहोति इति वाक्यमपि ज्ञातं। तेन वाक्येन कर्मोत्पत्तिविधिः भवति, अतः तेन वाक्येन कर्म तावत् उत्पन्नम्, अवगतम्। कर्मस्वरूपमात्रं बोधितं भवति, तस्मात् दद्राजुहोति इति वाक्येन तु केवलं गुणः विधीयते, होमोद्देशेन गुणः विधीयते, अतः होमस्य साध्यत्वं भवति इति ज्ञायते। तदुच्यते यदा तु अग्निहोत्रं जुहोति इति होमविधायकं वाक्यान्तरम् आलोच्यते, इदं वाक्यम् आलोचितं, तदा होमस्य वाक्यान्तरेण एव विहितत्वात् होमः प्राप्तः। प्राप्तः होमः पुनः उच्यते चेत् व्यर्थमेव खलु। किमर्थमिति चेत् प्राप्तमेव पुनः बोधयति चेत् सर्वितचर्वणमेव भवति। सर्वितचर्वणं नैव अङ्गीक्रियते, पृष्ठपेषणम् इत्युच्यते। अतः होमस्य वाक्यान्तरेण एव विहितत्वात् तदुद्देशेन गुणमात्रं विधीयते, होमोद्देशेन गुणः दधिरूपगुणः अङ्गं विधीयते इति आलोचनात् न मत्वर्थलक्षणा, मत्वर्थलक्षणा नैव भवति। अत एव उक्तं पार्थसारथिमिश्रैः। पार्थसारथिमिश्राः इति महामीमांसकाः, ते उदयनाचार्येभ्यः प्राक् स्थितवन्तः इति केचन वदन्ति। ते तु भाट्टमीमांसकेषु मूर्धन्याः। अधुनातनकाले भाट्टमीमांसापि नास्ति, प्राभाकरमीमांसापि नास्ति, मीमांसाशास्त्रमेव विरलं जातं, नैव प्रचारे अस्ति। तदानीं तु एते भाट्टमीमांसकाः शास्त्रदीपिकायां, न्यायरत्नमालायां, सर्वेष्वपि तैः तन्त्ररत्नमिति एकः ग्रन्थः, एवं न्यायरत्नाकरः इति श्लोकवार्तिकस्य व्याख्या, सर्वेष्वपि ग्रन्थेषु प्राभाकरमतं सम्यक् खण्डयन्ति। खण्डनं इत्येव तत्र भवति। ते शास्त्रदीपिका इति ग्रन्थं रचितवन्तः, तत्र तैः अभिहितम्। अत एव उक्तं पार्थसारथिमिश्रैः आघार अग्निहोत्राधिकरणे फलतो गुणविधिः अयं न प्रतीतितः इति। आघार अग्निहोत्राधिकरणम् इति एकम् अधिकरणमस्ति। आघारम् आघारयति, अग्निहोत्रं जुहोति इत्येवमादि वाक्यानि श्रूयन्ते। आघारं नाम घृतमस्ति खलु, घृतस्य क्षारणं नाम सेचनं भवति, तदपि सन्ततं भवति, अविच्छिन्नं भवति इत्युच्यते। अवक्रं भवति, वक्रं न, एकरूपेण गमनं, सर्पस्य गतिः वक्रगतिः भवति, एवं न भवति, तादृशक्षारणं भवति। आघारम् आघारयति, अग्निहोत्रं जुहोति इत्यपि एकं वाक्यं भवति। तत्र आघारहोमः एवम् अग्निहोत्रहोमः, आघाराख्यं कर्म, अग्निहोत्राख्यं कर्म इति उच्यते अस्माभिः। तद् नामधेयं वा
अथवा गुणो वा एवं रीत्या तत्र विचारितं। तत्र विचार्य पूर्वपक्षी गुण एव अस्तु अङ्गत्वमेव तत्र अस्तु यदि आक्षेपति, सिद्धान्ते तु नैव अङ्गीकृतं। तत्र पूर्वपक्षी किं वदति, कर्मोत्पत्तिविधिः इति अङ्गीक्रियते चेत् द्रव्यं नास्ति, देवता नास्ति, तत् कथं सिद्ध्यति इति पृच्छति। तत्र इदं वाक्यमस्ति, फलतो गुणविधिः अयं न प्रतीतितः इत्यस्ति। फलतः गुणविधिः अर्थात् एकं वाक्यमस्ति चेत् पूर्वमेव उक्तं पूर्वापरपर्यालोचना आवश्यकी। केवलम् आहारम् आहारयति अग्निहोत्रं जुहोति इति वाक्यमस्ति, तत्र द्रव्यं नास्ति, देवता नास्ति, अतः कर्मविधायकं वाक्यं न, गुणविधायकमेव इत्येवं न। कर्म यागस्य द्वे रूपे खलु, द्रव्यं देवता इति यागस्य द्वे रूपे। अत्र रूपं नास्ति, द्रव्यमपि नास्ति, देवतापि नास्ति, कथं कर्मोत्पत्तिविधिः इति आक्षेपति सः। तत्समये वयं किं वदामः, अन्येन वाक्येन गुणः प्राप्तश्चेत् अनेन वाक्येन कर्म प्राप्यते। कर्म अनेन वाक्येन तद् बुद्धिस्थं भवति। अतः फलतः गुणविधिः अयं न प्रतीतितः। एकं वाक्यं भवति, तस्मात् वाक्यात् यत् प्रतीतं तन्मात्रं नैव स्वीकार्यं, परन्तु पूर्वापरवाक्यपर्यालोचनया तत्सर्वम् अन्वयं स्वीकृत्य तदनन्तरम् अस्माभिः अर्थः ग्राह्यः। अत्र फलतः गुणविधिः के दद्ना जुहोति, पैसा जुहोति इत्यादि वाक्येषु अत्र द्रव्यं तावत् श्रुतं, द्रव्यं श्रुतम् अनन्तरमपि वक्ष्यन्ति सर्वं श्रुतं। श्रुतस्य द्रव्यस्य कर्माकाङ्क्षा भवति, कर्म किम् इति भवति। तदानीम् आहारम् आहारयति अग्निहोत्रं जुहोति इत्यादि वाक्यानि कर्म बोधयन्ति। अतः तस्य अङ्गस्य अत्र कर्म किम् इति चेत् कर्मणा विना अङ्गं नैव भवति, नैव सिद्ध्यति। अङ्गेन विना द्रव्येन विना कर्म न भवति। अत एव अत्र फलतः गुणविधिः। वाक्यं सर्वं श्रुत्वा फलं भवति। एतत् इदं अग्निहोत्र नाम शब्दः पदं नामधेयवाची। एवम् आहारम् आहारयति इति वाक्यं नामधेयबोधकम् इति ज्ञायते। अतः सर्वाण्यपि पदानि आलोच्य फलतः ज्ञातव्यम् इति आहार अग्निहोत्रादिकरणे पारसारथिमिश्रैः अभिहितं शास्त्रदीपिकायाम्। अतः अयं न प्रतीतितः, केवलं प्रतीतिं मात्रं सर्वत्र पूर्वमेव उक्तम्, इदं रजतम् इत्यादि ज्ञानम् आगच्छति, तदेव प्रमाणम् इति न। सर्वत्र एवं नैव प्रमाणं। यत् अबाधितं वाक्यं तदेव प्रमाणं भवति, यत् बाधितं तत्तु नैव प्रमाणम्। एवं केवलप्रतीत्या नैव सर्वं सिद्ध्यति। फलतः यत्र पर्यवस्यति तत्रैव वाक्यार्थो वा स्वीकार्यः। अतः फलतो गुणविधिः अयं न प्रतीतितः इति। एवञ्च अत्र विधानेवानुवादे वा इति वार्तिकस्य प्रयोजकं किम् इति चेत् अत्र अग्निहोत्रं जुहुयात् इति वाक्यं नैव पर्यालोचितं। दद्ना जुहोति इति वाक्यम् एकमेव ज्ञातम् आलोचितम्। एवं षष्ठाद्यन्यायः ज्ञातः, प्रतिपदाधिकरणन्यायार्थः, भावार्थाधिकरणन्यायार्थः, एते सर्वेपि ज्ञाताः। एतत् सर्वम् आलोच्य अत्र दद्ना जुहोति इति वाक्यस्य दधिपताहोमेन इष्टं भावयेत्। एवं धात्वर्थस्य करणत्वेनैव अन्वयः इति विधानेवानुवादे वा यागः करणमिष्यते इति वार्तिकम् आगतम् इति एका योजना। परन्तु भट्टकुमारपादाः कीदृशः परमप्रामाणिकाः इत्युक्तं। ते कीदृशं ग्रन्थं निर्मितवन्तः? नाम श्लोकवार्तिकं,
तन्त्रवार्तिकं टुट्टिका इति तत्पूर्वम् एकः ग्रन्थः तैः विरचितः नैव लभ्यते इत्यपि अस्ति तथा अस्ति अतः एवं ग्रन्थः तैः विरचितः तस्मिन् ग्रन्थे अनालोच्य एवं वदन्ति वा अनालोच्य नैव वदन्ति अग्निहोत्रं जुहुयात् इति वाक्यं न आलोचितम् एवं रीत्या तत् कथं भवति तादृशाः आचार्याः नैव भवन्ति भट्टकुमारपादाः अतः यद्वा इति यद्वा पक्षः अत्र प्रस्तुतः यद्वा एतत् वार्तिकम् अधिकारविध्यभिप्रायम् अधिकारविधिः अस्ति चेत् तत्र गुणविधिर्वा भवतु अनुवादो वा भवतु विधिर्वा भवतु सर्वत्रापि अधिकारवाक्ये धात्वर्थस्य करणत्वेनैव अन्वयः इति नियमः अस्ति धात्वर्थस्य करणत्वेनैव अन्वयः भवति तदर्थम् अधिकारविध्यभिप्रायं ह्यः उक्तं कुलतैः फलस्वाम्यबोधको विधिः अधिकारविधिः इत्युच्यते अतः फलस्वाम्यं तत्र बोध्यते तस्मात् अधिकारविध्यभिप्रायम् इत्युक्तम् पश्यन्तु उद्भिदायजेत इत्यादीनाम् अधिकारात् अधिकारविधित्वात् उद्भिदायजेत पशुकामः इत्यस्ति अत्र पशुकामनामान् उद्भिदायागेन पशुं भावयेत् इति वाक्यार्थः भवति तत्र एतत् अधिकारविधिः इत्युच्यते फलस्वाम्यं बोध्यते तत्र हि यागः विधीयताम् उत्पत्तिवाक्यसिद्धः वा अनूद्यताम् उत्पत्तिवाक्येन तत्र किमर्थम् एवम् उच्यते इति चेत् उद्भिदायजेत पशुकामः इति वाक्यमेव उत्पत्तिविधिः अधिकारविधिश्च यतः वाक्यान्तराभावात् एकमेव वाक्यम् उत्पत्तिविधित्वेन अधिकारविधित्वेन च मीमांसकैः अङ्गीकृतं परन्तु दर्शपूर्णमास इष्टिः भवति तद् यदाग्नेयः अष्टाकपालः इति वाक्यमस्ति तेन वाक्येन कर्म उत्पन्नं भवति कर्मोत्पत्तिविधिः यदाग्नेयः अष्टाकपालः अमावास्यां पौर्णमास्यां अच्युतो भवति इति वाक्यमस्ति तेनैव वाक्येन उत्पत्तिवाक्येन कर्म तावत् उत्पन्नं विहितम् इति अङ्गीकृतम् अनन्तरं तु दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति अपरं वाक्यं तेन वाक्येन अधिकारः ज्ञायते नाम स्वर्गकामनावान् पूर्वम् उक्तं खलु जानाति इच्छति इति इच्छति इच्छा वाञ्छा यस्य अस्ति तस्यैव खलु प्रवृत्तिः भवति वेदेन यागाः बहवः बोधिताः नैव अनुतिष्ठन्ति कुतः इच्छा नास्ति चेत् कथम् अनुतिष्ठन्ति अतः इच्छया एव प्रवृत्तिः भवति तस्मात् अत्र दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत स्वर्गकामनावान् अत्र अधिकारी भवति तस्यैव फलभोक्तृत्वं भवति इति कृत्वा अधिकारवाक्यं तत् एकत्र उद्भिदायजेत पशुकामः इत्यत्र एकमेव वाक्यं उत्पत्तिविधित्वेन अधिकारविधित्वेन च अङ्गीकृतं तत्र गत्यन्तराभावात् वाक्यान्तरं नास्ति अतः तत्र अङ्गीकृतं परन्तु दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र तु एवं न अनुवादः एव प्राप्तं कर्म यदाग्नेयः अष्टाकपालः इति वाक्येन कर्म प्राप्तं दर्शपूर्णमास इष्टिः आग्नेय इष्टिः प्राप्ता तस्याः इष्टेः फलमत्र उच्यते दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्यद्वयेपि धात्वर्थस्य करणत्वेनैव अन्वयः इति अत्र उच्यते तत्र हि यागः विधीयताम् अधिकारविधौ यागः विधीयताम् उत्पत्तिवाक्यसिद्धः वा अनूद्यताम् उत्पत्तिवाक्यसिद्धः यागः अनुवाद्यते तदपि भवतु उभयथा अपि धात्वर्थस्य करणत्वेन अन्वयः अनुवादस्थले वा विधिस्थले वा उभयत्रापि करणत्वेनैव धात्वर्थः अन्वयति अन्वयात् तृतीयान्तस्य तद्वाचित्वं दर्शपूर्णमासाभ्याम् एवम् उद्भिदा इति तृतीयान्तं पदं भवति तयोः पदयोः अधिकारविधौ अत्र करणत्ववाचित्वम् अङ्गीकृतम् अन्यथा अन्वय अनुपपत्तेः दर्शपूर्णमासाभ्याम् इत्यस्ति यजेत इत्यस्ति यजेत इति यजि धात्वर्थस्य साध्यत्वेन भवति चेत् दर्शपूर्णमासाभ्यां यागं भावयेत् इति न अन्वयति
अन्वयः नैव उपपद्यते अतः अन्यथा अन्वय अनुपपत्तेः इति तस्मात् गुणविदो एवञ्च विधाने वा अनुवादे वा इति वाक्यम् अधिकारविधिविषयकम् अतः नैव दोषाय किमर्थमिति चेत् इयं कारिका विधाने वा अनुवादे वा इयम् इति तन्त्रवार्तिककारिका उद्भिदधिकरणे एव अस्ति उद्भिदधिकरणे नाम प्रथमाध्याये चतुर्थपादे उद्भिदशब्दस्य नामधेयं स्थाप्यते तत्रैव इदं वाक्यमस्ति उद्भिदाजित पशुकामः इति अतः तत्रैव भवति इति कृत्वा अधिकारविधिविषयकमेव इयं कारिका इत्युच्यते तस्मात् गुणविधौ विना अपि लक्षणाम् अन्वयोपपत्तेः गुणविधिः अस्ति तत्र दद्नाजुहोति वा अस्तु अथवा सोमेन चेत् इति वा भवतु सर्वत्रापि गुणविधौ कथम् अन्वयः इति चेत् अन्वयोपपत् मत्वर्थलक्षणां विनापि अन्वयः भवत्येव न मत्वर्थलक्षणा न भवति अतश्च सोमेन चेत् इत्यत्र न विशिष्टविधानं विशिष्टविधिः इति नैव सम्भवति तत्र किन्तु गुणमात्रविधानं सोमेन यजेत यदि सोमेन यागेन इष्टं भावयेत् दद्ना होमं भावयेत् इतिवत् सोमेन यागं भावयेत् सोमेन यागेन इत्युक्तं सोमेन यागं भावयेत् इत्येव तत्र वाक्यतात्पर्यम् यागः तु ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यस्मिन् वाक्ये विधीयते इत्येव युक्तम् अतः यः अधिकारविधित्वेन उक्तः स एव अत्रापि उत्पत्तिविधिः अस्तु ज्योतिष्ठोमेन स्वर्गकामो यजेत इति तेन वाक्येनैव कर्म उत्पन्नं भवति सोमेन यजेत इति तु गुणः मात्रं विधीयते इत्येव युक्तम् अन्यथा मत्वर्थलक्षणापत्तेः मत्वर्थलक्षणा भवति मत्वर्थलक्षणा सम्भवति चेत् दोषः लक्षणा नैव आश्रयणीया इति पूर्वपक्षसारः अधुना सिद्धान्तः उच्यते अत्र उच्यते अत्र यागोद्देशेन सोमविधौ न मत्वर्थलक्षणा सोमेन चेत् इति वाक्येन मत्वर्थलक्षणा अनावश्यकी केवलं गुणमात्रविधाने सति अत्र मत्वर्थलक्षणा अनावश्यकी केवलं गुणमात्रविधानम् अस्तु यागः अन्येन वाक्येन यदि प्राप्यते अन्येन वाक्यान्तरेण यागः प्राप्तः तर्हि गुणमात्रविधानमेव युक्तम् परन्तु अत्र उच्यते यद्यपि यागोद्देशेन सोमविधौ न मत्वर्थलक्षणा तथापि यागस्य अप्राप्तत्वात् यागः नैव प्राप्तः ज्योतिष्ठोमयागः नैव प्राप्तः सोमलता तत्र उपयुक्ता इति कृत्वा सोमयागः इति उच्यते वस्तुतः ज्योतिष्ठोमयागः इत्येव तस्य नाम सः यागः नैव एतावता प्राप्तः केनापि वाक्येन नैव यागः विहितः अतः अप्राप्तत्वात् सोमेन यजेत इत्यत्र न यागोद्देशेन सोमविधानं सम्भवति यागमुद्दिश्य सोमः विधीयते इति भवता उच्यते पूर्वपक्षिणा तद् न घटते कुत इति चेत् यागः न प्राप्तः प्राप्तश्चेत् उद्देश्यभावः तस्य भवति नैव प्राप्तश्चेत् कथम् उद्देश्यत्वम् अतः सोमविधानं न सम्भवति न च ज्योतिष्ठोमेन इत्यादिना यागस्य प्राप्तत्वात् तदुद्देशेन गुणमात्रं दीयते इति वाच्यं ज्योतिष्ठोमेन स्वर्गकामो विजेते इति वाक्यमस्ति तेन वाक्येनैव कर्म तावत् प्राप्तम् अतः तदुद्देशेन सोमविधानम् इत्युच्यते इति चेत् न अधिकारविधित्वात् अधिकारविधेः उत्पत्तिविधित्वं न सम्भवति ह्यः तैः महेश्वरन् महाभागैः सुष्ठु उपपादितं यत् सर्वं पुनः वक्तव्यं चेत् उच्यते नाम वाक्यद्वयमस्ति सोमेन जयते इति एकं वाक्यं ज्योतिष्ठोमेन स्वर्गकामो जयते इति अपरं वाक्यम् उभयत्रापि अत्र एकं विधीयते चेत् तत्र द्वयं विधेयं भवति तत्र एकं चेत् अत्र द्वयं विधेयं भवति तत्र विनिगमकं किम् इति प्रश्नः आगच्छति विनिगमकं किम् इति चेत् केवलफलस्वाम्यबोधको विधिः तत्र
फलं कदा भवति अन्ते एव अन्ते एव परन्तु प्रथमं यागः ज्ञेयः अनन्तरं यागस्य साधनं ज्ञेयं नाम द्रव्यादिकं तदनन्तरमेव यागकरणं तदनन्तरमेव फलोत्पत्तिः तदनन्तरं च फलानुभूतिः एवं रीत्या गच्छति अतः ज्योतिष्ठोमेन इत्यादिना यागस्य प्राप्तत्वात् तदुद्देशेन गुणमात्रं विधीयते इति न च वाच्यम् इति न वक्तव्यम् कुतः तस्य अधिकारविधित्वेन उत्पत्तिविधित्व अनुपपत्तेः उत्पत्तिविधित्वं नैव उपपद्यते ज्योतिष्ठोमेन स्वर्गकामो जयते इत्यस्य कुतः कर्मस्वरूपमात्रबोधकः विधिः उत्पत्तिविधिः उत्पत्तिविधिर्नाम कर्मस्वरूपमात्रं कर्मस्वरूपं नाम पूर्वे उक्तं द्वे रूपे इति द्रव्यं वा देवता वा इति सोमेन यजेते इत्यत्र एकं द्रव्यं सोमलतारूप द्रव्यं तत्र उक्तं भवति अतः कर्मोत्पत्तिविधित्वं तस्य वाक्यस्य अङ्गीकर्तुं शक्यते परन्तु ज्योतिष्ठोमेन स्वर्गकामो यजेते इत्यत्र तु केवलं स्वर्गरूपफलम् अभिहितं भवति सम्बन्धः फलस्वामी सम्बन्धः तत्र उक्तः तावदेव अतः कर्मस्वरूपमात्रबोधकः विधिः उत्पत्तिविधिः तेन च विहितस्य कर्मणः फलविशेषसम्बन्धमात्रम् अधिकारविधिना क्रियते कर्म प्रथमम् एकेन वाक्येन विहितं भवति विहितस्य कर्मणः फलसम्बन्धमात्रम् अस्य कर्मणः इदं फलम् इति बोध्यते अधिकारविधिना क्रियते फलविशेषसम्बन्धबोधकस्य अधिकारविधित्वात् फलविशेषसम्बन्ध सर्वत्रापि अत्र विधिः इति उच्यते चेत् सर्वत्रापि फलम् अवश्यं भवत्येव अतएव विश्वजिताय जयत इत्युच्यते विश्वजिन्यायः इत्युच्यते विश्वजिताय जयत इति उच्यते चेत् तत्र फलं नास्ति विश्वजिताय यजेते इति वाक्ये फलं नैव श्रुतं किं फलम् इति पृच्छ्यते चेत् स स्वर्गः स्यात् सर्वान् प्रत्यविशिष्टत्वात् इति जैमिनीयं सूत्रं चतुर्थाध्याये विचार्यते अतः स्वर्गः सर्वेषामपि इष्टतमः भवति अतः स्वर्गः फलत्वेन कल्प्यताम् कुत इति चेत् फलेन विना विधेः सार्थक्यं न सिद्ध्यति यदि सार्थक्यम् आवश्यकं तर्हि फलं तावत् अवश्यं भवेदेव अत्र फलं स्वर्ग एव फलत्वेन कल्प्यते इति तत्र सिद्धान्तः कृतः एवञ्च विशेषफलं सर्वेषां स्वर्गः भवति तत्रैव वाक्यानि सन्ति सर्वेभ्यः ज्योतिष्ठोमः सर्वेभ्यः दर्शपूर्णमासौ इत्यस्ति सर्वेभ्यः ज्योतिष्ठोमः नाम यावन्ति फलानि अपेक्षितानि तेषां सर्वेषां फलानां कृते एकैकः प्रयोगः कार्यः मम स्वर्गः आवश्यकः चेत् तदर्थं ज्योतिष्ठोमि यागः मम पशुः आवश्यकः चेत् तदर्थं एवम् ऐश्वर्यमिति चेत् एकवारम् एवं रीत्या कर्तव्यः इत्यस्ति अतः फलविशेषः भवति अतः स्वर्गकामो यजेत इति तत्र अस्ति एवञ्च तेन च विहितस्य कर्मणः फलविशेषसम्बन्धः तत्र बोध्यते अधिकारविधिना क्रियते फलविशेषसम्बन्धबोधकस्य अधिकारविधित्वात् फलसम्बन्धबोधको विधिः अधिकारविधिः इति अनन्तरमेव आगच्छति तत्र आगामिनि सप्ताहे पाठयिष्यन्ति अधिकारविधित्वात् यदा अत्र वदन्ति आचार्याः एव यदाग्नेयः अट्टाकपालः भवति इति आग्नेययागः विहितः अनेन वाक्येन अतः आग्नेययागस्य उत्पत्तिविधिः यदाग्नेयः अट्टाकपालः अमावास्यायां पौर्णमास्यां च अच्युतो भवति इत्येव वाक्यम् अनेन वाक्येनैव कर्म तावत् उत्पन्नं भवति अतः अट्टाकपालः भवति इति एतत् विहितस्य कर्मणः अनेन कर्मणा वाक्येन फलं नैव ज्ञायते फलं न ज्ञातं केवलं कर्म ज्ञातं तस्य कर्मणः फलं किम् इति चेत् फलविशेषसम्बन्धमात्रं दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्यं विधत्ते अनेन वाक्येनैव स्वर्गरूपं फलं दर्शपूर्णमास इष्टेः भवति इति ज्ञायते अतः इति वाक्यं विधत्ते इति तस्य अधिकारविधित्वं न उत्पत्तिविधित्वं दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्यस्य
अधिकारविदित्वमेव न तु उत्पत्तिविदित्वम् एवमेव अत्रापि सोमेन यजेत इत्यस्य उत्पत्तिविदित्वम् ज्योतिष्ठोमेन स्वर्गकामो यजेत इति वाक्यस्य तु अधिकारविदित्वम् एवमेव स्वीकार्यम् इति अत्र सिद्धान्तः अभिहितः तदुपरि पृच्छति सत्यं दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्यमस्ति तस्य वाक्यस्य अधिकारविदित्वम् अङ्गीक्रियते कुतः नो चेत् यदाग्नेयः अष्टाकपालः इति वाक्यमस्ति तस्य वाक्यस्य अनर्थक्यं वैयर्थं स्यात् वाक्यं श्रुतं श्रुतस्य वाक्यस्य वैयर्थ्यं नैव अङ्गीकार्यं सार्थक्यमेव वक्तव्यं यदि कर्मोत्पत्तिविदित्वं नाङ्गीकृतं तदानीम् इदं वाक्यं व्यर्थं स्यात् अतः वैयर्थ्यप्रसङ्गवारणाय तस्य वाक्यस्य उत्पत्तिविदित्वम् अङ्गीकृतम् अत्र तु एवं नास्ति खलु तत् पृच्छति स्यादेतत् दर्शपूर्णमासाभ्याम् इत्येतस्य न उत्पत्तिविदित्वं सम्भवति उत्पत्तिविदित्वं नैव सम्भवति यदाग्नेयः अट्टाकपालः इत्यादि वाक्य अनर्थक्यापत्तेः अनर्थक्यं प्रसजति अतः नैव तत् अङ्गीकार्यं न हि तदा तेन कर्म विधीयते तस्य दर्शपूर्णमासा यदाग्नेयः अट्टाकपालः इति वाक्यमस्ति दर्शपूर्णमासाभ्यां स्वर्गकामो यजेति इति वाक्येनैव दर्शपूर्णमास इष्टिः प्राप्ता इति चेत् यदाग्नेयः अट्टाकपालः इति वाक्येन किं प्राप्यते यतः कर्मणः दर्शपूर्णमासाभ्यां स्वर्गकामो यजेति इति वाक्येन प्राप्तत्वात् एतद् वाक्यं व्यर्थं स्यात् न हि तदा तेन कर्म विधीयते तस्य दर्शपूर्णमासाभ्यां इत्यनेन विहितत्वात् नापि गुणविधानं सम्भवति गुणविधानमपि न भवति कुत इति चेत् अष्टाकपालः आग्नेयः इति अग्निसम्बन्धः देवतासम्बन्धः द्रव्यसम्बन्धः इति सम्बन्धद्वयम् उक्तं कर्म प्राप्तं चेत् प्राप्ते कर्मणि नानेको विधातुं शक्यते गुणः इति प्रातः उक्तम् अतः एकं कर्म प्राप्तं प्राप्ते कर्मणि अनेके गुणाः नैव विधीयन्ते वाक्यभेदापत्तेः इति पूर्वमेव दूषितम् अतः यदाग्नेयः अट्टाकपालः इति वाक्येन गुणमात्रं विधीयते इति वक्तुं न शक्यते कुतः अत्र देवतापि उक्ता एवं द्रव्यमपि उक्तं एतद्द्वयमपि तत्र उच्यते चेत् तदानीं वाक्यभेदः भवति वाक्यभेददोषपरिहाराय अत्र अङ्गीकार्यं नापि गुणविधानं सम्भवति प्राप्ते कर्मणि अनेकविधाने वाक्यभेदापत्तेः वाक्यभेदप्रसङ्गः दोषः अतः आग्नेयः अष्टाकपालः इत्यस्य उत्पत्तिविदित्वं तस्य अङ्गीक्रियते अतः तत्र पश्यन्तु अप्राप्तेति विधीयन्ते बहवोऽपि एकयत्नतः इत्युक्तं यदाग्नेयः अष्टाकपालः इति वाक्येन देवता द्रव्यम् एवं कर्म एतत् त्रयमपि विहितं भवति विशिष्टविदित्वं तत्र अङ्गीकृतम् अष्टाकपाल इति पुरोडाशः आग्नेयः इति अग्निदेवता सम्बन्धि पुरोडाशविशिष्ट कर्म आग्नेययागरूप कर्म अत्र विहितम् इति विशिष्टत्वं तत्र अङ्गीकृतम् अतः यदि कर्म न प्राप्तं तत्र तु बहूनि तत्र विधीयन्ते एव तत्र दोषः नास्ति यत्र तु कर्म पूर्वमेव प्राप्तम् अन्येन वाक्येन प्राप्तं चेत् बहूनि विधीयन्ते चेत् वाक्यभेदो दोषः अतः तदुच्यते अतः आग्नेयः अष्टाकपालः इत्यस्य उत्पत्तिविधित्वं दर्शपूर्णमासाभ्याम् इत्यस्य च अधिकारविधित्वं युक्तम् तत्रस्तु नाम वाक्यद्वयमस्ति एकस्य अधिकारविधित्वम् अपरस्य उत्पत्तिविधित्वम् इत्यस्तु ज्योतिष्ठोमेन इत्यस्य तु अधिकारविधेः उद्भिदायेदपशुकामः इत्यादिवत् उत्पत्तिविधित्वेपि अत्र किमुच्यते स्वमेन जयते इति वाक्यमस्ति दद्नाजुहोति इतिवत् तद्वाक्यं ज्योतिष्ठोमेन सुखकामो विजयते इति वाक्यमस्ति इदं वाक्यं तु उद्भिदायेदपशुकामः इतिवत् एकं वाक्यम् उद्भिदायेदपशुकामः इत्यस्यैव उत्पत्तिविधित्वम् अधिकारविधित्वं च अङ्गीकृतं मीमांसकैरेव एवमेव अत्रापि अस्तु ज्योतिष्ठोमेन इत्यस्य तु अधिकारविधेः
उत्पिदायेत पशुकामः इत्यादिवत् उत्पत्तिविधित्वेपि उत्पत्तिविधित्वम् अङ्गीक्रियताम् तथापि स्वीक्रियमाणे न कस्यचित् अनर्थक्यम् द्वयोः वाक्ययोः सत्त्वात् सोमेन जयति इति वाक्यस्य गुणविदित्वम् ज्योतिष्ठोमेन स्वर्गकामो जयते इति वाक्यस्य उत्पत्तिविदित्वम् अधिकारविदित्वम् एतद् द्वयमपि अस्तु तत् अतः यदाग्नेयः अट्टाकपालः इति वाक्यं यदा अनर्थं भवति उत्पत्तिविदित्व अनङ्गीकारे एवम् अनर्थक्यं किमपि नास्ति कस्यापि वाक्यस्य अनर्थक्यं नैव सम्भवति तस्मात् अत्र ज्योतिष्ठोमेन स्वर्गकामो यजति इति वाक्यमेव उत्पत्तिविधिः इति वदति पूर्वपक्षी अतः सोमेन यजति इत्यस्य गुणविदित्वात् यागोद्देशेन सोममात्रविधानात् च न वाक्यभेदः वाक्यभेदो न भवति अतः दर्शपूर्णमासवाक्यं यदाग्नेयः अट्टाकपालः इति वाक्यम् एतदन्यत् अत्र सोमेन यजेत ज्योतिष्ठोमेन स्वर्गकामो यजेत इति वाक्यं च अन्यत् अतः तयोः व्यत्यासः अस्ति इति कृत्वा अत्र उत्पत्तिविदित्वं ज्योतिष्ठोमवाक्यस्यैव अस्तु यदि पूर्वपक्षिणा आक्षिप्यते तत्र समाधिः मा एवं सत्यं सोमेन यजेत इत्यत्र गुणमात्रविधाने वाक्यभेदो न भवत्येव ज्योतिष्ठोमेन इत्यनेन अधिकारविदित्वमात्रम् अङ्गीकृतं तस्य उत्पत्तिविदित्वम् अङ्गीकृतं चेत् को दोषः इति चेत् ज्योतिष्ठोमेन इत्यस्मिन् वाक्ये कर्मस्वरूपे तस्य च फलसम्बन्धे विधीयमाने गौरवलक्षणः वाक्यभेदः अस्ति एव गौरवलक्षणः वाक्यभेदः इति वाक्यभेदः द्विधा भवति कथं नाम एकं वाक्यं छः भित्त्वा उच्यते चेत् वाक्यभेदः एकः तत्र अथवा एकस्य वाक्यस्य पुनरावृत्तिः आवृत्तिं कृत्वा उच्यते चेत् अपरः वाक्यभेदः इत्युच्यते एवं द्वेधा वाक्यभेददोष गौरवं भवति नाम खण्डशः उच्यते चेत् सोमेन यागं भावयेत् यागेन इष्टं भावयेत् इति खण्डशः तत्र उच्यते चेत् तदानीं वाक्यभेदः इत्युच्यते अत्र ज्योतिष्ठोमेन स्वर्गकामो यजेत इति वाक्यमस्ति तत्र आवृत्तिः कार्या ज्योतिष्ठोमेन स्वर्गकामो यजेते इति वाक्येन उत्पत्तिविदित्वम् इति चेत् एकवारम् आवृत्तिः तस्य वाक्यस्य पुनः ज्योतिष्ठोमेन स्वर्गकामो यजेते इति वाक्यस्य फलसम्बन्धबोधकत्वं बोधनीयं तदर्थं बोधकत्वं वक्तव्यम् इति कृत्वा तद्बोधनाय ज्योतिष्ठोमेन स्वर्गकामो यजेते इति पुनः एकवारम् आवृत्तिः कार्या एवञ्च आवृत्तिद्वयं भवति अतः गौरवलक्षणः वाक्यभेदः इत्युच्यते सोमेन यजेत इत्यत्र अस्माभिः मत्वत्तलक्षणमात्रम् आश्रीयते तत्र प्रातः एव उक्तं सोमेन यजेत इत्यत्र सोमशब्दोपरि मधु प्रत्ययः मत्वर्थलक्षण आश्रिता अतः पदे दोषः अत्र तु वाक्ये दोषः आवृत्तिरूप दोषः अत्र भवति अतः दोषद्वयं भवति पदे दोषः एवं वाक्ये दोषः वाक्यदोषापेक्षया पददोषः अल्पः न्यूनः अतः पददोष एव स्वीकार्यः वाक्यदोषस्तु महान् दोषो भवति अतः सः नैव ग्राह्यः इत्युच्यते अत्र अतः तदुच्यते गौरवलक्षणः वाक्यभेदः अस्ति एव सोमेन यजेत इति एतद् वाक्यविहितकर्मणः फलसम्बन्धमात्रविधाने तद् अभावात् लाघवात् गौरवलक्षणवाक्यभेदः नास्ति वाक्यस्यैव आवृत्तिः नैव भवति अनन्तरम् अतः गौरवं नास्ति गौरव अभावात् वाक्यभेददोषोऽपि नास्ति अतः एतदेव स्वीकार्यं सोमेन यजेते इत्यस्य उत्पत्तिविदित्वं तत्र तु ज्योतिष्ठोमेन इति वाक्यस्य तु अधिकारविदित्वम् एवम् अङ्गीक्रियते चेत् वाक्यभेदो दोषः न भवति गौरवलक्षणवाक्यभेदोऽपि नास्ति केवलं पदे लक्षणादोषः लक्षणादोषस्य तात्पर्य अविरोधाय
अङ्गीकृतः इति कृत्वा नैव दोषाय तदपि अस्माभिः अङ्गीक्रियते एव। अतः सोमेन यजेत इति एतद्वाक्यविहितकर्मणः फलसम्बन्धमात्रविधाने तदभावात् वाक्यभेदाभावात् लाघवात् लाघवमस्ति। तर्हि उद्भिदः चेत् पशकामः इत्यत्र उत्पत्तिविधित्वम् अधिकारविधित्वम् अङ्गीकृतम्। एतादृशदोषः तत्र अस्ति इति चेत् तत्र वाक्यान्तराभावात् एवम् अङ्गीकृतम्। अत्र तु एवं नास्ति। उद्भिदः चेत् इत्यत्र तु वचनान्तर अभावेन अगत्या तदा आश्रयणम् अगत्या तदाश्रयणं गतिः नास्ति। अतः एकस्यैव वाक्यस्य उत्पत्तिविधित्वम् अधिकारविधित्वं द्वयमपि तत्र अङ्गीकृतम्। अत्र तु एवं नास्ति इत्युच्यते। न च सोमेन यजेत इत्यत्रापि कर्मणः स्वरूपे गुणे च विधीयमाने वाक्यभेदस्यादिति वाच्यम्। वाक्यभेदः गौरवलक्षणो वाक्यभेदः अधिकारविधेः उच्यते चेत् दोषो भवति इत्युक्तं खलु। अत्रापि सोमेन यजेते इत्यत्र कर्मस्वरूपं बोध्यते द्रव्यमपि बोध्यते। एतत् द्वयस्यापि बोधने एकेन वाक्येन तदानीं वाक्यभेदतः दोषः तदस्य एव इति चेत् तत्र समाधिः उच्यते। न च सोमेन यजेत इत्यत्रापि कर्मणः स्वरूपे गुणे च विधीयमाने कर्म विधीयते गुणस्य विधीयते इति उच्यते चेत् वाक्यभेदस्यादिति वाच्यं न वाच्यं। श्रूयमाणेन विधिना गुणस्य अविधेयत्वात् सोमवता यागेन भावयेत् इत्येव तात्पर्यं। वाक्यार्थः एवमेव भवति। तेन किं भवति गुणः नैव विधेयः। अत्र गुणः नैव विधेयः गुणविशिष्टः यागः विधीयते इत्येव। यागः मात्रम् अत्र विधीयते कर्ममात्रविधानम् अविधेयत्वात् अविहितत्वात् विशेषणविधेः आर्थिकत्वात् विशेषणं सर्वत्र आर्थिकमेव भवति इति। पश्यन्तु नीलोघटः इत्युच्यते। नीलोघटः इति उच्यते चेत् नैल्यविशिष्टघटः इत्युच्यते। तत्र नीलशब्देन किं गृहीतं वस्तु गृहीतम् उत गुणमात्रं गृहीतम् इति चेत् मीमांसकाः वदन्ति गुणः द्रव्यपरिच्छेदकः इति। गुणः द्रव्यपरिच्छेदकः। नीलोघटः इति उच्यते चेत् रक्तौघटः व्यावृत्तः अतः द्रव्यपरिच्छेदको भवति इति। अद्वैतिनः किं वदन्ति स्वरूपमात्रं तत्र बोध्यते। नैल्यमपि न गृहीतं घटोऽपि न गृहीतः केवलं वस्तुमात्रं सन्मात्रं गृहीतम् इति ते वदन्ति। विशिष्टाद्वैतिनस्तु नैल्यविशिष्टघटः गृहीतः इत्युच्यते। यत्किमपि भवतु तत्र विशेषणं तु अत्र आर्थिकमेव। घटः नीलो घटः इत्यनेन वाक्येन नीलशब्देनापि वस्तु एव गृह्यते। अत एव पश्यन्तु पूर्वमेव तदनम् आगच्छति। तदनन्तरम् अरुणया पिङ्गाक्ष्या एकहायिन्या सोमं क्रीणाति इत्यस्ति। अत्र एकहायिन्या पिङ्गाक्ष्या गवा इत्यनेन द्रव्यमुच्यते। अरुणया इति वाक्यं पदं तु गुणवाची भवति। गुणवाचिना शब्देन कथं द्रव्यस्य ग्रहणम् इति चेत् द्रव्यपरिच्छेदद्वारा इति मीमांसकैः अङ्गीक्रियते। वयं किं वदामः सर्वत्र गुणवाची वा द्रव्यवाची वा भवतु सर्वत्र गुणशब्दोऽपि द्रव्यवाची एव भवति। अयं सात्विकः इति उच्यते चेत् कोऽर्थः सत्त्वगुणविशिष्टः इत्येव अर्थः। एवं रीत्या अस्माभिः स्वीक्रियते। अतः सर्वत्र विशेषणं तु आर्थिकं भवति अर्थात् गृह्यते। सोमवता इति उच्यते चेत् सोमवान् यागः तेन इत्यर्थः आयाति। अत्र सोमशब्दः विशेषणं भवति। विशेषणस्य केवलम् अर्थादेव सिद्ध्यति न तु कण्ठोक्तिः भवति इत्यर्थः। अतः उभयविधानं नास्ति एकस्यैव विधानं। तदुच्यते श्रूयमाणेन विधिना गुणस्य अविधेयत्वात् विशेषणविधेः आर्थिकत्वात् आर्थिकत्वमेव तत्र भवति विधेयत्वं। सर्वत्र हि विशिष्टविधौ विशेषणविधिः आर्थिकः। जैमिनि महर्षिः किं करोति मया होमः अनुष्ठेयः क्षीरमाणय इति वदति। नाम छात्रः शिष्यः पृच्छति विशिष्टविधिः नाम कः इति पृच्छति। वदामि इति वदति। तदानीं
जैमिनिमहर्षिः आदिशति मया होमः कार्यः क्षीरमाणय क्षीरमाणयति महर्षेः कोपः आगतः मया क्षीरमेव आवश्यकम् उक्तं भवतः किमर्थं पात्रम् आनीतं पात्रेण विना क्षीरं कथम् आनयितुं शक्यते अत्र पात्रम् आनय इति नोक्तं परन्तु पात्रेण विना क्षीरम् आनयितुं नैव शक्यते अत्र पात्रं तु विशेषणं भवति आर्थिकं भवति तत् नैव वक्तव्यं तद् विशेषणम् आर्थिकमेव खलु अतः विशेषणत्वेन तद् भाति तत्र आर्थिकमेव तत् न तु विशिष्टविधौ तदेव उच्यते सर्वत्र हि विशिष्टविधौ विशेषणविधिः आर्थिकः इत्युच्यते अदेव पश्यतु का आगच्छति इति पृच्छति तदानीं काचन स्त्री स्वशिशुना सह आगच्छति स्वशिशुं गृहीत्वा आगच्छति इति वदति तत्र किम् वयस्कः शिशुः तेन सह एषा स्त्री आगच्छति अनन्तरम् एकः पृच्छते का आगच्छति गर्भिणी स्त्री आगच्छति इति उच्यते गर्भिणी स्त्री नाम तस्याः उदरे एकः शिशुः अस्ति इति उच्यते वा गर्भिणी स्त्री आगच्छति इति विशिष्टविधिः तत्र तु शिशुः अस्ति एव नाम जीवति शिशुः अस्ति तथापि जीवन् शिशुः यद्यपि तत्र अस्ति तथापि शिशुः नैव गृहीतः गर्भिणी स्त्री इति उच्यते चेत् विशिष्टविधौ अत्र शिशुः नैव गृहीतः विशेषणं तु आर्थिकमेव भवति अतः तदुच्यते अत्र सर्वत्र हि विशिष्टविधौ विशेषणविधिः आर्थिकः ज्योतिष्टोमेन इत्यस्य तु उत्पत्तिविधित्वे कर्मस्वरूपं फलसम्बन्धः च उभयं श्रूयमाणेन एव विधिना विधातव्यम् अतः वाक्यभेदो दोषः उत्पत्तिविधित्वमपि तेन विधिना बोद्धव्यम् एवं फलसम्बन्धोऽपि तेन बोधनीयः एवञ्च द्वयमपि साक्षात् कण्ठतः वक्तव्यं भवति अतः तत्र वाक्यभेदः तदवस्थये एव भवति सोमेन यजेत इत्यत्र तु सोमवतायागेन इष्टं भावयेत् उच्यते चेत् विशेषणम् आर्थिकमेव भवति अतः वैशिष्ट्यमेव याग एव विधीयते विशेषणं द्रव्यं सोमरूपद्रव्यं तु केवलम् आर्थिकमेव अतः नैव वाक्यभेदः इत्युच्यते अतः ज्योतिष्टोमेन इत्यस्य तु उत्पत्तिविधित्वे कर्मस्वरूपं फलसम्बन्धश्च इति उभयं श्रूयमाणेन एव विधिना विधातव्यं तर्हि तस्य वाक्यस्य द्विवारम् आवृत्तिः स्यात् द्विवारम् आवृत्तिः इति भवति चेत् वाक्यदोषः गौरवलक्षणः वाक्यदोषः तत्र भवति अतः वाक्यभेदो दोष एव विधातव्यमिति दृढः गौरवलक्षणः वाक्यभेदः इति उच्यते अद्य एतावता अलम् श्वः ते आगमिष्यन्ति यतः वार्तिकम् उदाहृतं भवति तद् वार्तिकं वक्तव्यं चेत् अवकाशः समयः अधिकतया अपेक्षितः अतः अलम् गुणविधौ मत्वर्थलक्षणा निरूपणात् आरभ्य नाम सोमेन यजेत इत्यत्र सोमवता यागेन इष्टं भावयेत् इति सिद्धान्ते स्वीक्रियते तत्र दध्ना जुहोति इतिवत् गुणविधानमेव अस्तु इति स्वीकृत्य गुणविधावपि मत्वर्थलक्षणा अस्ति इति सिद्धान्त्येकदेशी पृच्छति तदानीं तस्य समाधानं नास्ति गुणविधौ मत्वर्थलक्षणा न भवति इति सिद्धान्तः कृतः सोमेन यजेत इत्यत्र च मत्वर्थलक्षणा अवश्यं स्वीकर्तव्या भवति उत्पत्तिविधित्वमेव अत्र स्वीकर्तव्यम् इत्येवम् आचार्यैः सुष्ठु प्रतिपादितम् श्वः सूर्यनारायणभट्टाः शृङ्गगिरितः आगच्छन्तः सन्ति ते इतः परं पाठयन्ति अत्र अस्माकं विभागाध्यक्षाः TSR नारायणन् महाभागाः कार्यशालायाः अस्याः संयोजकाश्च एते एव भवन्ति वस्तुतः अद्य उमेश भट्टवर्याः तेषां कक्ष्या आसीत् परन्तु
तेषाम् अग्रजा दिवङ्गता इत्यस्मात् कारणात् ते अत्र आगन्तुं न शक्ताः। अतः कार्यशालायाः अस्याः विच्छित्तिः मा भूत् इति वेदनामपि सोढ्वा आचार्याः अत्र आगत्य अस्मान् अन्वगृह्णन्। अतः सभामर्यादां रक्षयितुं यद्यपि ते एव संयोजकाः तथापि धन्यवादसमर्पणं नमस्कारपूर्वकं फलप्रदानपुरस्सरं अहमेव करिष्यामि। परन्तु ते तु एवं ते 17 आगमिष्यन्ति पुनः 16 सायङ्काले प्रायः सायङ्काले तेषाम् एवम् एवम् 17 प्रातः ते एव आगमिष्यन्ति। अद्य इयं कार्यशाला अत्रैव समीप्सति। सर्वेभ्यः धन्यवादाः। शान्तिमन्त्रेण समीप्सति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्वः साक्षात् 8 सर्वैः अत्र भाव्यम् इति प्रार्थ्यते। धन्यवादाः। यथा पूर्वम्।